भवन्तः जानन्ति व्यासश्री परिवारस्य अयं शास्त्ररक्षा प्रयासः, शास्त्र प्रचार प्रयासः, शास्त्रीणां मेलन प्रयासः प्रायशः एकवर्षात् पूर्वमेव प्रारब्धः। तत्र प्रायशः न तथा विद्वांसः सन्ति भारतवर्षे ये अत्र न संयुक्ताः, येषां कृपाबारी अत्र न पतितम्। अस्तु, क्रमशः एवं प्रकारेण अस्माकं धारा प्रचलति। इयं धारा भवति शास्त्रीय धारा, यस्याः धारायाः विनाशः कदाचित् न भवति, विकासः भवति एव। वैदिक साहित्यमुदरीकृत्य बहुव्याख्यानानि जातानि, दर्शनशास्त्रमुदरीकृत्य व्याख्यानानि अपि जातानि। इदानीं व्याकरणशृङ्खला चलति। तत्र व्याकरणशृङ्खलायां स्वतन्त्रतया एव समासस्य उपरि चर्चा चलति। तत्र चर्चार्थं समागताः महामहिमशालिनः भारतस्य प्रतिष्ठाः विद्वांसः एव समागताः। तैव अत्र आगत्य विदुषां पुरस्तात् अस्याः व्याख्यानमालायाः स्वातन्त्र्यं भवति। अत्र ये श्रोतारः सन्ति ते तावत् जनकाः भवन्ति वक्तॄणां, ते तावत् शास्त्रीय तत्त्वानां तलस्पर्शि विद्वांसः सन्ति। तेषां पुरस्तात् आगत्य यदा अस्माकं वैखरी निर्गच्छति तदा तु वैखरी संस्कृता भवति, अस्माकमपि सौभाग्यं भवति गुरूणां पुरतः शास्त्रालोचनं। तदेव केवलं भगवत्याः आशीर्वादेन अचिरात् एव सत्पति महोदय आगच्छन्ति। एतदर्थं अस्माकं भाषणस्य समृद्धिः कालस्य च ह्रासः भवति। अस्तु, ते तु सदा सर्वदा अत्र आगत्य अस्मान् प्रोत्साहयन्ति। मन्यः अद्य कालः समागतः अस्ति समासस्य तृतीयचरणे, यत्र बहुब्रीहि समासम् उदरीकृत्य अस्माकं युवानः विद्वांसः यदि वा अपलितकेशाः तथापि शब्दशास्त्रे फलितकेशाः। यदि वा अस्माकं पुरस्तात् कदाचित् चर्मणः वृद्धत्वं न दृश्यते, किन्तु बुद्धेः वृद्धत्वं वयं तावत् अनुभवामः। एतादृशाः विद्वांसः भवन्ति जदुवीर स्वरूप शास्त्री महोदयाः। इमे विद्वांसः शब्दशास्त्रे कृतभूरि परिश्रमः अस्माकं प्रियव्रतस्य भाषायां ते भवन्ति पीतपातञ्जलजलाः। बहु शोभनं विशेषं। अतः अनुप्रासेन सह यदा विशेषणस्य प्रयोगः क्रियते तदा तु वैखरी स्वयमेव समलङ्कृता भवति। इयं महिमा भवति अस्माकं संस्कृतशास्त्रस्य। अस्तु, अद्य स्वागतार्थं समागताः सन्ति भारतस्य लब्धप्रतिष्ठाः विद्वांसः कपिलशेखराः। अद्वितीय काव्यरचना प्रविशन्ति। समीक्षकत्वेन मार्गदर्शकन्ति आचार्यः किशोरचन्द्र पाणिवर्यः। अन्ये च बहवः सह अत्र सन्ति। अन्येपि अस्माकं मित्रमणयः हरेकृष्ण पट्जोशी महोदयाः, येषां तु भागवते यथा गति तथैव व्याकरणशास्त्रे गति। शब्दानां चयने, शब्दानाम् उपस्थापने, श्लोकरचनायाम् इमे भवन्ति अप्रतिहतगतयः। अन्यः इदानीं यत्र विश्वविद्यालये ते सन्ति स विश्वविद्यालयस्तु इदानीम् A++ इति मान्यतामेव प्राप्नोति। अतः अस्तु, अन्येपि बहवः विद्वांसः अत्र अस्माभिः सन्दृश्यन्ति। सर्वे आचार्याः स्नेहवशात् शास्त्रश्रवण इच्छया कदाचित् अस्माकं प्रति स्नेहस्य प्रदर्शनाय समागताः सन्ति। सर्वेषामेव स्वागतं। बिहारी आचार्य हरेकृष्ण सत्पथि महोदयाः कार्यक्रमे
मंगलाचरणम् उपस्थापयिष्यते। तिरुपत्याः वैदिकाः दुर्गाशरणरथ महोदयाः सन्ति। अस्माकं सर्वेषां प्रियाः प्रियव्रत महोदय। गुरुदेव आवाज ठीक किया जाए थोड़ा जी, आवाज ठीक किया जाए महोदय। अस्याः तरण्याः सार्धैकवर्षात् पूर्वं संकल्पितः सोऽयं संकल्पः साम्प्रतं प्रकल्परूपेण परिणतो दृश्यते। शतज्ञानदीप व्याख्यानमाला इति यः संकल्पः आचार्यैः षडङ्गवर्यैः अत्र संकल्पितः सोऽयम् इदानीं प्रकल्पः परिणतो दृश्यते। तत्र वैदिकवाङ्मयं दर्शनं च आश्रित्य 50 व्याख्यानानि एतावता सम्पन्नानि। साम्प्रतं व्याकरणशृङ्खलायामपि 16 व्याख्यानानि एतावता सम्पन्नानि। अद्य 17 व्याख्यानमिदम् अस्य सम्पूर्णस्य संकल्पनस्य ये आधारभूताः महीरुहसदृशाः सारस्वत इष्ट्याम् अस्यां ये ब्रह्मी तृतीय चरणे अस्माकं प्रार्थनाम् उररीकृत्य समागताः सन्ति। दाक्षिणात्य औत्तराः उभय परंपरा प्राप्त विद्याः आचार्याः माथुराः सन्तोपि साम्प्रतं मिथिलादेशं मंड अलङ्कुर्वाणाः आचार्याः अस्मन्मित्रमणयः सतीर्थ्याः समाने गुरौ उपविश्य एव आवाम् अध्यगीष्वहि तत्तादृशाः आचार्याः वीरस्वरूप शास्त्री महाभागाः युव विद्वत्सु प्रथितनामानः अमी आचार्याः। अतः प्रसंगेऽस्मिन् सनति अत्र स्वागतं व्याहरामि। तथैव अस्य संकल्पनस्य साफल्याय ये कटिबद्धाः आचार्याः सर्वदा अस्माकं समुत्साहने बद्धदीक्षाः आचार्याः भवन्ति। अखिल भारते लब्धप्रतिष्ठाः आचार्याः तत्तच्छास्त्रेषु कृतश्रमाः आचार्याः। यथा षडङ्गिवर्यैः उक्तं ये अत्र वक्तारः भवन्ति तेषां जनकसदृशाः तत्तादृशाः आचार्याः। प्रोफेसर किशोरचन्द्र पाढिवर्याः, प्रोफेसर कृष्णकान्त शर्मणः, प्रोफेसर अन्ये बहवः वरिष्ठाः विद्वांसः अत्र प्रतिभानुवासरं सोत्साहम् अत्र समागच्छन्ति। अस्मदग्रजाः यथा उक्तम् आचार्यैः हरेकृष्ण पट्टजोशिवर्याः शब्दशास्त्रे कृतश्रमाः तेषां शब्दवैखरीं शृण्मश्चेत् नितान्तं मनः आन्दोलितं भवति। तत्तादृशस्य कार्यजातस्य सूत्रधारभूतेभ्यः अलंकारशास्त्र नदीष्णेभ्यः अस्मद्गुरुकल्पेभ्यः डॉक्टर बुद्धेश्वर षडङ्गिवर्येभ्यश्च प्रणामाञ्जलिं विनिवेदयन् इतरेभ्यः विद्वन्मचर्चिकाभ्यः प्रणामाञ्जलिं विनिवेदयन् शास्त्रम् अधिजिगान् समानेभ्यश्च छात्रेभ्यश्च यथामान्यं प्रदाय अत्र
साम्प्रतं संहिता ब्राह्मणादि ग्रंथेषु कृतश्रमान् विशिष्टान् वैदिकान् दुर्गाशरण रथवर्यान् अनुरुन्धे यत् वैदिक मंगलेन सभामिमाम् आरभन्ताम् इति। रथवर्याः। श्री गुरुभ्यो नमः। हरि ओम। अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणा बुभौ बिभर्म्यहमिन्द्राग्नि अहमश्विनोभा अहं सोमवाहनसं बिभर्म्यहं त्वष्टारमूतपूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुन्वै अहं राष्ट्री संगमनी वंशिकीतुषी प्रथमा यज्ञियानां स्थात्राम्भूर्या वेशयन्ती अम्बे अम्बिके अम्बालिके नमानयति कश्चन सशस्त्रस्सु कस्सु भद्रिकां पील्लवासिनी। हरि ओम। मंगलमाचरितवद्भ्यः मांगलिकेभ्यः आचार्येभ्योऽपि वयमत्र मंगलम् सम्प्रति उपस्थितान् विदुषां वाचिकं स्वागतार्थम् अहम् अस्य कार्यजातस्य अस्याः व्याख्यानमालायाः समन्वयकाः आचार्याः षडङ्गिवर्याः तान्ते यद् वाचिकस्वागतपुरस्सरं सर्वान् श्लाघयन्तु इति। आचार्याः षडङ्गिवर्याः। हरिः ओम्। सदस्याः मया तु भूमिका इतः पूर्वम् उपस्थापिता, तथापि सभा मर्यादा पुरस्सरमेव आदौ अस्याः सदस्यः ये सभापतयः भवन्ति अस्माकं प्रिय गुरवः आचार्य हरिकृतारः सकलेषु शास्त्रेषु प्राच्य पाश्चात्य शास्त्रेषु तलस्पर्श विद्वांस हरिकृष्ण सत्पथि महोदयाः, तेषां छायायामेव वयम् अतः आदौ तेषां चरणकमले पुनः पुनः प्रणतिततिं प्रदाय स्वागतवाक्यै एव सभादयामि। मन्यः अत्र अद्य मुख्य वक्तृत्वेन आधारपुरुषत्वेन ये समागताः सन्ति आचार्याः डॉक्टर यदुवीर स्वरूप शास्त्रीपादाः भवन्तः जानन्ति। एतेषां परिचयस्तु अस्माकं संयोजकवर्गेण प्रदत्त एव। इदानीं कामेश्वर सुन्दरभङ्गा संस्कृत विश्वविद्यालये शब्दशास्त्रम् अध्यापयन्ति। युवानः अपि शास्त्रीय भाषण स्पर्धायां विजयिनः भवन्ति। एतेषाम् आचार्याणां विजयवैखरी सर्वदा कीर्तिमति भ्रमति नास्ति अत्र संदेहस्य अवसरः अद्य अस्माकं सौभाग्यात् सम्प्राप्ताः, अतः तेषामपि स्वागतं करोमि। तेभ्यः स्वागतवाक्यं व्याहरामि। अत्र किशोरचन्द्र पाढीवर्याः न केवलं भारतस्य अपि तु विश्वस्य वरिष्ठेषु शाब्दिकेषु प्रमुखाः सन्ति। यत्र कुत्रापि भवन्तः गच्छन्तु किशोरचन्द्र पाढीवर्याणाम् एव कीर्तिततिः सदा सर्वदा भ्रमति। अतः ते आचार्याः अपि अत्र अद्य समुपस्थिताः सन्ति। तेभ्यः स्वागतवाक्यं व्याहरामि, तेषां चरणकमले नतिदतिं च प्रयच्छामि। अत्र ये संयोजकत्वेन उपस्थिताः सन्ति अस्माकं प्रियव्रत महोदयाः अस्तु वस्तुतः शब्दशास्त्रस्य तलस्पर्श विद्वांसः, अपि च काव्यरचनायां दक्षाः भवन्ति, संयोजनकर्मणि अपि दक्षाः भवन्ति, सम्पादनकर्मणि अपि दक्षाः एव सन्ति। अतः तेषामपि अत्र सभायां स्वागतं क्रियते। अन्यः दुर्गाशरणरथ येषां मुखारविन्दात् विघातिनी वाक् समागता आचार्याः दुर्गाशरणरथ महोदयाः, तेषामपि स्वागतम् अत्र क्रियते। अस्माकं प्रशान्तकुमार महला महोदयाः अद्य प्रायशः अनुपस्थिताः सन्ति, अन्यत् कर्मे एव व्यस्ताः सन्ति, तेषामपि स्वागतं व्याह्रियते। विश्वनाथ महत टेक्निशियन् भवति। यस्तावत्
अस्माकं सर्वाणि भाषणानि नित्य यूट्यूब मध्ये स्थापयति। संस्कृतस्य छात्रः तस्यापि स्वागतमत्र क्रियते। अहं तु पश्यामि अद्य तु सरस्वती तुल्याः बह्व्यः मातरः अद्य सन्ति। वस्तुतः दुर्गा पूजा भवति मातॄणामेव पूजा। एतदर्थम् अद्य शब्दवैखरीं श्रोतुं शास्त्रीपादानां मुखारविन्दात् सरस्वती निस्सरति। तया सरस्वत्या सभाजिताः सन्तु एव सत्यः इमे आचार्याः अद्य विराजमत्यः सन्ति। अतः तासामपि स्वागतं व्याह्रियते। बहवः वरिष्ठाः विद्वांसः अत्र विजय श्रवण इत्यादि अहं तु पश्यामि सन्ति। हरे कृष्ण पट्टजोशी महोदयाः, कुलदीप कुमार महोदयाः, नवीन कुमारी महोदया हरियाणातः, राजस्थानतः समागताः सन्ति अस्माकं प्रियमित्राणि। अपि च केरलतः समागताः सन्ति नारायण महोदयाः, तिरुपतितः समागताः सन्ति आचार्याः, अर्पणा महोदयाः अपि अत्र विराजमानाः सन्ति। अस्तु, सर्वेषां कृते स्वागतवाक्यम् अहं व्याहरामि। मन्यः अस्माकं सौभाग्यं यत् व्यासश्री परिवारस्य अयं कार्यक्रमः सम्पूर्णं भारतम् एकत्रैव लैपटॉप मध्ये भवतु वा मोबाइल मध्ये भवतु स्थापयितुम् अद्य शास्त्रसूत्रेण सन्नद्धा। एतदर्थं सर्वेषां कृते पुनः पुनः स्वागतवाक्यं व्याहरामि। अस्तु, धन्यवादः। स्वागतिकेभ्यः आचार्येभ्योऽपि वयं स्वागतमत्र व्याहरामः। इदानीम् अस्य सारस्वतकार्यस्य ये मूलभूताः आचार्याः, येषां सदुपदेशेन वयम् अस्मिन् कर्मणि वयं प्रवृत्ताः भवेम। नय प्रणयशीलाः आचार्याः, सर्वनय प्रणयशीलाः आचार्याः इति कथनेन असत्यवाद विभीषिका, तत्तादृशाः आचार्याः सर्वतन्त्र स्वतन्त्राः इति तु विशेषणं तेषां कृते अपर्याप्तमिति मम इदानीं भाति। तत्तादृशाः आचार्याः अस्मदुपास्याः प्रोफेसर हरे कृष्ण शतपथिवर्याः अत्र अस्माकं संरक्षकत्वेन सर्वदा उपतिष्ठन्ते। अतः तान् अहं प्रसङ्गेऽस्मिन् अनुरुन्धे यद् कार्यक्रमस्य उद्देश्यम् उक्त्वा अस्मान् स्व अनुग्रह भाषणेन अनुगृह्णन्तु इति। आचार्याः शतपथिवर्याः। धन्यवादाः। सर्वेभ्यः नमो नमः। अद्य अस्माकं परमं सौभाग्यं यदा समग्र भारतवर्षे नवरात्रि परिपालन महोत्सवः अस्माभिः परिपाल्यते, तस्मिन् समये व्यासश्री परिवार पक्षतः इयं व्याख्यानमाला आयोज्यते। अद्यतनं भाषणं नवरात्रि मध्ये एव आगच्छति। एतदर्थं दुर्गायाः जगज्जनन्याः दुर्गायाः अद्य यत् स्वरूपम् अस्माभिः पूज्यते सा भवति स्कन्दमाता। प्रथमं शैलपुत्री च, द्वितीयं ब्रह्मचारिणी, तृतीयं चन्द्रघण्टेति कुष्माण्डेति, चतुर्थकं पंचमं स्कन्दमातेति, षष्ठं कात्यायनीति च, सप्तमं कालरात्रीति महागौरीति च, अष्टमं नवमं सिद्धिदात्री च, नवदुर्गा प्रकृतिता। दुर्गा एव भवति अस्माकं शक्तिः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वयं सर्वे जानीमः व्याकरणशास्त्रेण सार्धं भगवतः शिवस्य महान् सम्पर्कः विद्यते। यदा नवपञ्चवारं डम्बरुनादः सञ्जातः तस्मिन् समये 14 सूत्राणाम् आविर्भावः सञ्जातः। अयोन रुल्लुक एवं अयों जुहयवरट इत्यादि। तत्र ननाद ढक्कां नवपञ्चवारं शिवेन सा महती सिद्धिः सर्वेषां कृते। अहं चिन्तयामि नवरात्रि मध्ये पुनः व्यासश्री परिवार पक्षतः इदं व्याख्यानं न भविष्यति, पुनः नवरात्रेः अनन्तरम् एव भविष्यति। भवतु। अद्य अस्माकं व्याख्यानम् उपस्थापयितुं ये उपस्थिताः सन्ति
ते भवन्ति अस्माकम् अत्यन्तं प्रियतमाः सहृदयाः सुहृदः अस्माकं विद्वांसः वरेण्यः विद्वांसः जदुबुरस्वरूप महोदयाः। तान् महोदयान् अहं व्यक्तिगतरूपेण जाने। ते यदा छात्राः आसन् तिरुपति मध्ये व्याकरण विभागे तदा महता श्रमेण एव व्याकरणस्य अध्ययनं तैः कृतम्। सर्वदा ते निष्ठापराः कर्तव्यपरायणाः परिश्रमिणः भवन्ति। अतः भगवतः कृपया सम्प्रति ते मिथिलादेशे पाठयन्तः सन्ति। मिथिलादेशः अपि संस्कृतस्य एका भूमि भवति, उर्वरा भूमि भवति। मथुरा नगरी भवति। मथुरा नगरी अपि यत्र अस्माकं महान् आलङ्कारिकः रसगंगाधरस्य कर्ता पंडितराज जगन्नाथः तत्रापि मथुरायाम् आन्ध्रदेशे यद्यपि जन्मग्रहणं कृतवान् तथापि मथुरायामेव जीवनस्य अन्तिमसमयं सः यापितवान्। अतः मथुरा भवतु, तिरुपतिर्भवतु, वा उत्कलप्रदेशस्य पुरी भवतु, वा बिहारखण्डस्य मिथिला भवतु, एताः सर्वा नगर्यः अथवा उत्तरप्रदेशस्य वाराणसी भवतु, एताः सर्वा नगर्यः ऐतिहासिकनगर्यः भवन्ति। एतासु नगरेषु बहु प्राचीनकालात् 200 वर्षेभ्यः प्रागपि संस्कृतस्य चर्चा आसीत्। वयं सर्वे आनन्दिताः। जदुगुरस्वरूपस्य अध्ययनं वेंकटेश्वर क्षेत्रे तिरुपति क्षेत्रे संजातम्। काश्या सार्धमपि तेषां सम्पर्कः अस्ति। मथुरायां तेषां जन्म, सम्प्रति मिथिलायामेव कर्म भवति। अतः ते कर्मसिद्धाः योगिनः महान्तः वैयाकरणाः अस्माकम् अनुरोधानुसारेण अद्य आगत्य अस्मान् सर्वान् प्रोत्साहयन्ति। तदर्थं व्यासश्री परिवार पक्षतः अहं पुनरेकवारं तेभ्यः शुभाभिनन्दनम् अभिवादनं च विनिवेदयामि। जदुगुरस्वरूपस्य अस्माकं तस्य भाविकालः मंगलमयः भवति, मधुमयः भवति। यतः ये परिश्रमं कुर्वन्ति, ये तपस्यां कुर्वन्ति, तेषां तपस्विनां परिश्रमिणां कदापि क्लेशः वा तपस्या निरर्थका न भवति। अद्य जं विषयम् आधारीकृत्य ते कथयन्ति, स्वकीयं भाषणम् उपस्थापयन्ति, सोऽपि विषयः अतीव उपादेय विषयः, सर्वेषां कृते एव उपादेयः। व्याकरणं तु मुखं व्याकरणं स्मृतम् इत्यपि यद्यपि वेदम् आधारीकृत्य वेदस्य कृते मुख्यम् इति उक्तम्, वेद अर्थस्य अवबोधनार्थं, तथापि लौकिक संस्कृतस्य कृते अपि व्याकरणं मुख्यं भवति। मुखं व्याकरणं स्मृतम्। लौकिक संस्कृते जानि जानि शास्त्राणि विद्यन्ते, 18 शास्त्राणि। वेदान् विहाय अन्यानि जानि शास्त्राणि, पुराणानि भवन्तु, धर्मशास्त्रं भवतु, अर्थशास्त्रं भवतु, अलङ्कारशास्त्रं भवतु, न्यायशास्त्रं भवतु, धर्मशास्त्रं भवतु, न किमपि शास्त्रं बोद्धुं वयं समर्थाः भविष्यामः व्याकरणशास्त्रं विना। पुनः तत्रापि समासं विना, तत्रापि बहुव्रीहि समासं विना। बहुव्रीहि समासस्य महती आवश्यकता, महती प्रासंगिकता सर्वेषु स्थानेषु एव विद्यते। यदि समासानाम् उपयुक्त रूपेण तत्र वयम् अवबोधः अस्माकं न स्यात् तर्हि न केवलम् अवबोधे त्रुटिः भविष्यति, अस्माकं फलप्राप्ति प्रसंगे अपि त्रुटिर्भविष्यति। कदाचित् एवं समस्त पदानि सन्ति येषां पदानां कर्मधारयरीत्या समासः भविष्यति, बहुव्रीहीरीत्या समासः भविष्यति। यथेन्द्र शत्रुस्वरतोपराधात् यदि वयं समासानां मध्ये कः पारस्परिकः भेदः अस्ति
कुत्र कथम उच्चारणं भविष्यति, ह्रस्वस्य दीर्घस्य प्लुतस्य उच्चारणं कथम भविष्यति, कुत्र इतर पदार्थ प्राधान्यम अन्य पदार्थ प्राधान्यम पूर्व पदार्थ प्राधान्यम तद विषये यदि अस्माकं सम्यक्तया ज्ञानं न भवति तर्हि यथा उक्तम् अर्थहीन स्वरतो वर्णतो वा जथेन्द्र शत्रु स्वरतो पराधात्, इंद्र शत्रु इत्यस्य समास द्वारा एव तत्र भ्रांत समास द्वारा केवलं तत्र हानेः आविर्भावः संजातः, क्षतेः आविर्भावः संजातः। अतः वयं सर्वे समासस्य यत् तात्पर्यं तत् तात्पर्यं बुद्ध्वा समासानुसारं संस्कृत भाषायाः प्रयोगमेव वयं करिष्यामः। अस्माभिः प्रयोगः कर्तव्यः अपि, नो चेत् संस्कृत भाषा अस्माकं कृते माधुर्यमयी भाषा न भविष्यति, शास्त्रीय भाषा न भविष्यति, अथवा लालित्यपूर्ण भाषा न भविष्यति। गीतगोविन्दया बारंबारम् उच्यते, गीतगोविन्दस्य भाषा माधुर्यमयी भवति। कुतः समासानां विन्यासः जयदेवेन एवं प्रकारेण कृतः, तत्र सारल्यं विद्यते, सरसता विद्यते, मधुरता विद्यते, सर्वं विद्यते। ललित लवंगलता परिशीलन कोमल मलय समीरे इति एकमेव समस्तपदम्। भवन्तः पश्यन्तु तत्र कथं माधुर्यस्य संरक्षण पुरस्सरं जयदेवेन समस्तपदानां प्रयोगः कृतः। तेनैव प्रकारेण समासस्य प्रयोगः शास्त्रेषु, विशेषतः अस्माकं साहित्यशास्त्रे नवपलाश पलाश वनंपुर स्फुट पराग परागत पंकजं मृदुलतांत लतांतमलोकयत् ससुरभिं सुरभिं शुभनोहरे। अत्र समस्त पदानां प्रयोग योगात् यमकालंकारस्य, कुत्रचित् अनुप्रासालंकारस्य, कुत्रचित् अन्येषाम् अलंकाराणाम्, उत्प्रेक्षादीनाम् उपमादीनाम् अलंकाराणाम् अपि तत्र सन्निवेशनं दृश्यते। अतः यदुवीर स्वरूप महोदयाः ते महान्तः विद्वांसः, ते न केवलं वैयाकरणाः, शास्त्रान्तरेषु अपि कृत भूरि परिश्रमाः। ते अद्य व्यासश्री परिवार पक्षतः एव अस्माकं समक्षं बहुब्रीहि समासम् आधारीकृत्य तस्य तात्पर्यम् आधारीकृत्य स्वकीयं व्याख्यानं प्रदास्यन्ति। मम दृढ्यान् विश्वासः विद्यते तत्र तेषां भाषणं श्रुत्वा तेषां भाषणस्य तात्पर्यं ज्ञात्वा अस्माकम् अद्य ये उपस्थिताः सन्ति अनुसन्धातारः, छात्राः, शिक्षार्थिनः, विद्यार्थिनः, अध्यापकाः तथा उपदेष्टारः सर्वेपि आमोदिताः भविष्यन्ति, आनन्दिताः भविष्यन्ति। भवतु युवा अयं विद्वान्, उदीयमानः अयं वैयाकरणः। अद्य अस्माकं ये अन्ये विद्यन्ते महान्तः वैयाकरणाः, के शर्मा महोदयाः, किशोरचन्द्र पाडी महोदयाः, राधा माधव दास महोदयाः, तेषां सर्वेषाम् आशीर्वादेन अयं विद्वान् यदुवीर स्वरूपः सः महीयान् भवतु, वरीयान् भवतु, तस्य भाविकालः मंगलमयः भवतु, मधुमयः भवतु इति भगवतः श्री वेंकटेश्वरस्य सविधे प्रार्थनां कृत्वा ये अद्य संयुक्ताः भवन्ति, अस्माकं सत्यनारायण आचार्याः तिरुपतितः, दिल्लीतः अपि भागीरथी नंद समेतः अन्ये बहवः एव योगदानं क्रमशः कुर्वन्ति। अस्माकं पुरीतः, उत्कल प्रदेशतः, पश्चिम बंगतः, उत्तर प्रदेशतः तथा दरभंगा विश्वविद्यालय पक्षतः अपि बहवः अत्र योगदानं कुर्वन्ति। तेषां सर्व अभिनन्दनम् अहं विनिवेद्य पुनरेकवार यदुवीर स्वरूपस्य कृते मम स्वागतम्, अभिनन्दनं, शुभकामनाः विनिवेद्य विरमामि विस्तरात्। धन्यवादाः, नमस्कारः।
नितान्तं कृतकृत्याः वयम् आचार्याणाम् आशीर्वादेन तेषाम् अनुग्रहः सर्वदा अस्मासु वरीवर्ति इत्यत्र नासत्यवाद विभीषिकाः तेषाम् अनुग्रहेणैव एतादृश सारस्वत कर्मणि वयं प्रवृत्ताः भवेम इत्यत्रापि न विसंवादः कस्यापि। अतः तेषाम् आशीर्वादेन वयम् अत्र आप्लाविताः। अतः तेषां चरणनलिनयोः पौनः पुण्येन प्रणतिततिः विनिवेदयामः। इदानीम् अत्र अन्य प्रमुखाः आचार्याः अस्माकं समीक्षकाः आचार्याः प्रोफेसर् किशोरचन्द्र पाढिवर्याः समागताः। अतः तेषामपि वाचिकं स्वागतमत्र विदद्मः। इदानीं सकालः समागतः यदर्थं सप्ताहादारभ्य वयमत्र निरीक्षमाणाः वर्तामहे। यथा आचार्यैः शतपतिवर्यैः उक्तं उदीयमानाः अमी वैयाकरणाः युवविद्वत्सु प्रथितनामानः नितान्तं परिश्रमशीलाः व्याकरणशास्त्रे कृतश्रमाः। नैकटिको अहं यतोहि निकटादेव पश्यामि अध्ययनकालादेव। अतः सतीर्थ्यः इति आदावेव विशेषणं दत्तवान्। प्रायशः 20 वर्षाणि अतीतानि तैः सह सम्बन्धः मम। कदाचित् अनुजत्वेन कदाचित् सुहृत्वेन तत् अस्माकं सम्बन्धः सर्वदा मधुरमयः सम्बन्धः भवति। अतः अस्माकं प्रार्थनां वरीकृत्य झटित्येव अहम् उपस्थास्ये इति वचनं दत्तवन्तः। तत्तादृशाः माथुराः साम्प्रतं मैथिलाः तान् आचार्यान् यदुवीरस्वरूपशास्त्रिवर्यान् अनुरुन्धे यद् बहुव्रीहि समासम् आश्रित्य समेषामपि न केवलं अत्र अनुसन्धातॄणाम् अपि तु अन्येषामपि यथा लाभाय स्यात् तत्तादृशं व्याख्यानं प्रदाय अस्मान् अनुगृह्णन्तु इति आचार्याः शास्त्रिवर्याः। श्री गुरुभ्यो नमः। ओम नमः पाणिनि कात्यायन पतंजलिभ्यः शब्द विद्या संप्रदाय कर्तृभ्यो महद्भ्यो गुरुभ्यः। विश्वेशं सच्चिदानन्दं वन्देऽहं योऽखिलं जगत् चरीकर्ति बरीभर्ति संजरीहर्ति लीलया। महदिदं प्रमोदस्थानं यदत्र व्यासायन दृष्ट प्रचालितस्य महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रस्य व्यासश्री परिवारेण समायोजितायाम् अस्याम् आंतरजालिक्यां परमपुनीतायां शतज्ञान दीप व्याख्यानमालायां आत्मानं प्राप्य आनंद तुंदिलो भवामि इति कथनेन शंका प्रतिः। किंच अस्याः व्याख्यानमालायाः ये सभापतयः सन्ति ते भवन्ति अस्माकं अत्यन्तं श्रद्धास्पदाः परमसम्माननीयाः हरे कृष्ण शतपथि महाभागाः। अमीहि अस्मत्कृते अत्यन्तं श्रद्धास्पदाः यतोहि इदं सर्वान् सूचयितुम् अहं गर्वम् अनुभवामि यद् अमीषां कौलपत्यकाले अहं राष्ट्रीय संस्कृत विश्वविद्यालये अध्यगीषि न केवलम् अध्यगीषि अपि तु अमीषां कौलपत्यकाले अहं तस्मिन्नेव विश्वविद्यालये अध्यजीगपम् इति अत्यन्तं मत्कृते गर्वस्य विषयः। तथा भूताः आचार्याः तेषाम् आचार्याणां वैदुष्यं प्रशासन पाठवं छात्रोद्धार व्याकुलतां च दर्शं
सर्वथा तच्चरणचिह्नम् अनुगन्तुम् अहं सर्वदा प्रायत अधुना प्रयतामहे। अतः तथा भूतानां परं श्रद्धेयास्पदानां विनयो मदीयाः साष्टांगाः प्रणामाः। किंच अत्र अस्यां व्याख्यानमालायां ये समन्वयकाः भवन्ति किंच समीक्षकाः भवन्ति ते भवन्ति शब्दशास्त्रपारंगताः, अत्यन्तं शब्दशास्त्रे लब्धयशस्काः, परं सम्माननीयाः किशोरचन्द्र पाढिवर्याः। तैः सह अस्माकं कश्चन विलक्षणः सम्बन्धः अस्ति। स च सम्बन्धः कः इति चेत् नियोज्य-नियोजकभावः सम्बन्धः अस्ति। यतोहि तिरुपति विद्यापीठे यदा प्रथमा मम नियुक्तिः तत्र अभूत् तदानीं ते तत्र नियोजकाः नाम पर्यवेक्षकत्वेन तत्र ते नियोजकाः अभूवन्। अहं नियोज्यः, अतः आवयोः नियोज्य-नियोजकभावः सम्बन्धः अस्ति इति वक्तुं पारयामः। अतः तेषां गुरुकल्पानां सन्निधौ अहम् अत्र किञ्चित् व्याख्यातुम् उपस्थितोऽस्मि। अतः तेषामपि चरणयोः मदीयाः प्रणामाः। किञ्च अस्य समग्रस्यापि कार्यक्रमस्य प्रधान संयोजकाः प्रोफेसर बुद्धेश्वर षडङ्गी महाभागाः अत्र विराजन्ते। तैः इयं परिकल्पना आकारीकृता, सा च परिकल्पना भवति क्षतज्ञानदीप व्याख्यानमालारूपा। सा इदानीं सततं प्रचलति। अतः तादृशेभ्यः संयोजकेभ्यः अपि मदीयाः प्रणामाः। किञ्च एतस्य समग्रस्यापि कार्यक्रमस्य सञ्चालकाः मम मित्रमणयाः प्रियव्रतमिश्रमहाभागाः भवन्ति। मन्येऽहं यदि ते न अभविष्यन् तर्हि इयं व्याख्यानमाला एतावत्पर्यन्तं नागमिष्यत् इत्यहं वक्तुं पारयामि। अतः ते अवश्यम् अत्र प्रशंसनीयाः, यतोहि संयोजकाः दुर्लभाः, सञ्चालकाः अपि दुर्लभाः एव भवन्ति इति मम अत्र अभिप्रायः। अतः तान् अपि प्रणम्य अत्र उपस्थिताः अन्ये ये विद्वांसाः तान् सर्वान्नपि विदुषः प्रणम्य गुरुकृपया यज्ञानं मया प्राप्तं तत्कृपया एव अत्र प्रस्तूयते। अस्माकं अद्यतनीयः यः विषयः अस्ति, भवन्तः विदन्त्येव यत्र श्रीमता भट्टोजी दीक्षितेन अष्टाध्यायीम् अतिक्रम्य सिद्धांत कौमुदी इत्याख्यो महान् ग्रन्थो व्यरचि। तस्मिन् च ग्रन्थे श्रीमता भट्टोजी दीक्षितेन संज्ञा प्रकरणं, परिभाषा प्रकरणं, संधि प्रकरणं, षड्लिंग प्रकरणं, अव्यय प्रकरणं, स्त्री प्रत्यय प्रकरणं, कारक प्रकरणं, ततः परं समास प्रकरणस्य निरूपणं व्यधायि। विभक्त्यर्थ निरूपणात् परं समास प्रकरणस्य निरूपणं श्रीमता भट्टोजी दीक्षितेन अकारि। तत्र कः हेतुः इति अस्माभिः अवश्यं विचारणीयः। किमर्थं न विभक्त्यर्थ निरूपणात् परं अन्यस्य कस्यचित् तिगन्त प्रकरणस्य, अन्यस्य वा कस्यचित् प्रकरणस्य उपक्रमः व्यधायि इति अस्माकम् अवश्यं प्रष्टव्यम्। तत्र इयं जिज्ञासा समुपतिष्ठते यत् विभक्त्यर्थ निरूपणात् परं समास प्रकरणस्य निरूपणं श्रीमता भट्टोजी दीक्षितेन कुतः कृतं। विद्वद्भिः अधिकयुः प्रतिपादन शैली अन्यस्मात् अन्यस्य भिन्ना भवति इति कृत्वा चर्वित चर्वणं न भवति।
अपि तु सर्वेषां प्रतिपादन शैली भिन्ना भिन्ना भवति इति मत्वा किञ्चित् अत्र उपोद्घात रूपेण अस्माभिः निरूप्यते। तर्हि विभक्त्यर्थ निरूपणात् परं समास निरूपणस्य संगतिः अवश्यं वक्तव्या। यतो हि विद्वद्भिः तत्र वृद्धैः प्रोक्तमस्ति नासंगतं प्रयुञ्जीत। यद्यत् निरूप्यं यद्यत्यनन्तरं निरूप्यं तत्तत् प्रसंगम भवेत् इति टीका ग्रंथेषु अस्माभिः प्राप्यते। तर्हि अत्र का संगति? कां संगतिम् आदाय श्रीमता भट्टोजी दीक्षितेन विभक्त्यर्थ निरूपणात् परं समासस्य निरूपणं व्यधायि तत्र संगति का भवति इति चेत् संगतेः लक्षणम् आदौ अस्माभिः ज्ञेयं, ततः परमेव संगति का इति वक्तुं पार्यते। तर्हि संगतेः लक्षणं तत्तत् टीका ग्रंथेषु इत्थम् अस्माभिः प्राप्यते। अनन्तराभिधान प्रयोजक जिज्ञासा जनक ज्ञान विषयः स्मरणानुकूल संबंध विशेषः एव संगतिः। पुनरेकवारम् उच्यते, यतो हि अत्र केचन छात्राः अपि संयुक्ताः सन्ति, तेषां कृते कदाचित् इदं लक्षणम् अश्रुतपूर्वकं स्यात्, अतः पुनरपि एकवारम् उच्यते कानां संगतिः इति चेत् अनन्तराविधान प्रयोजक जिज्ञासा जनक ज्ञान विषय स्मरणानुकूल संबंध विशेषः एव अत्र संगतिः। अत्र अस्याः संगतेः समन्वयः अपि अस्माभिः अत्र विधीयते। प्रकृते भट्टोजी दीक्षितेन समासस्य निरूपणं विभक्त्यर्थ निरूपणात् परं कृतमस्ति। तर्हि विभक्त्यर्थ निरूपणात् परं समासस्य निरूपणे अनन्तराभिधानं समासार्थ निरूपणम् एव। इदानीं क्रमेण लक्षणस्य समन्वयः। अनन्तराभिधानं विभक्त्यर्थ निरूपणात् परं समासार्थ निरूपणं, समासार्थ निरूपण रूपम् एव अनन्तराभिधानं। तादृश समासार्थ निरूपण प्रयोजक जिज्ञासा समासार्थ ज्ञानं में जायताम् इत्याकारक इच्छा रूपा एव जिज्ञासा। तादृश इच्छा प्रयोजिका या जिज्ञासा तादृश जिज्ञासा जनकं ज्ञानं किं, तथा सति समासार्थ ज्ञानं मदिष्ट साधनम् इत्याकारकं ज्ञानं। तादृश ज्ञान विषयः समासः एव। तादृश ज्ञान विषय समासस्य तादृश विषय संबंध, तादृश विषय स्मरणानुकूल संबंधः कः इति चेत् विभक्त्यर्थ आश्रित उद्देश्यता निरूपित समास निष्ठ विधेयताश्रयत्व रूप संबंधः अत्र प्रकृते अस्ति। एवं च विभक्त्यर्थ आश्रित उद्देश्यता निरूपित समास निष्ठ विधेयताश्रयत्व रूप संबंधः एव अत्र संगतिः। एवं च इत्थं भूताया संगतिः अस्ति, सा संगतिः अत्र अक्षरसा संगता भवति। इयं च संगतिः शास्त्रकृतिभिः षोडा प्रतिपादिता। सप्रसंगः उपोद्घातः हेतुता अवसरस्तथा निर्वाहकैक्य कार्यैक्ये षोडा संगतिरिष्यते। अत्र प्रकृते एतासु संगतिषु का संगतिः इति चेत् प्रसंगरूपा एव संगतिः। प्रसंगरूपा संगतिः इत्युक्ते तत्र विशेषणत्वेन प्रविष्टस्य प्रसंगस्य किं लक्षणम् इति चेत् तत्र उच्यते स्मृतस्य उपेक्षानर्हत्वम् एव अत्र प्रसंगः। तर्हि विभक्त्यर्थ निरूपणात् परं यदा विभक्त्यर्थस्य नाम कारक प्रकरणस्य निरूपणं कृतं तदानीं विभक्त्यर्थ आश्रितं किम् इति तत्र जिज्ञासः अध्यापकैः छात्रैः अवश्यं विधीयते। तर्हि विभक्त्यर्थ आश्रितं कार्यं किम् इति विचार चर्चायां तत्र अवश्यं गुरुभिः
अन्यैश्च उच्यते समास रूपम कार्यम। तर्हि विभक्त्यर्थ आश्रितं रूपं कार्यं समास रूपं कार्यं तत्र स्मृतं। प्रकृते तादृशस्य स्मृतस्य अत्र उपेक्षा अनर्ह इति रीत्या अत्र सप्रसंग संगतिः इति सर्वत्र टीका ग्रंथेषु लिख्यते। इत्थं भूतं विवरणं तु प्रायः तत्र न लिख्यते। इदं यद् विवरणं मया प्रस्तुतं तत्तु गुरुकृपया एव अत्र प्रस्तुतमस्ति। गुरुभिः यथा अहम् अध्यापितः तथैव अत्र अयं विचारः उपस्थापितः। एतावता विभक्त्यर्थ निरूपणात् परं समास निरूपणस्य प्रसंगः प्रसंग रूप संगत्याः विद्यमानत्वादेव इदानीं समासस्य निरूपणं श्रीमता भट्टोजी दीक्षितेन कृतम्। आस्तां तावत् इदानीं समासार्थस्य निरूपणं जातम्। ततः परं कोरां समासः इत्यपि अस्माभिः अवश्यं वेदितव्यम्। यतोहि यावत् पर्यन्तं समासस्य स्वरूपम् अस्माभिः न ज्ञायते तावत् पर्यन्तं विशेष भेदानां ज्ञानमपि वक्तुं न शक्यते। यतोहि अद्यतनीयः अस्माकं यः विषयः सः विशेष भेद पुरस्सर समास रूपः बहुव्रीहि समास रूपः एव विशेषः प्रतिपादन विशेषः इति। एवं च प्रकृते तर्हि समासस्य इदानीं व्युत्पत्तिः अस्माभिः त्रिधा उपलभ्यते। शास्त्रे समासस्य व्युत्पत्तिः त्रिधा। समसनं समासः इत्येका सूत्रेण घञ् प्रत्यये भावे तदानीं समसनं समासः इति तत्र अर्थः भवति। समसनं समासः इति व्युत्पत्त्या अनेकस्य पदस्य एकपदी भवनम् इत्यर्थः समासस्य आयाति इत्येका व्युत्पत्तिः। अपरा व्युत्पत्तिः कर्म घयन्त रूपा व्युत्पत्तिः। समस्यते असौ समासः। अत्र अकर्तरि च कारके संज्ञायाम् इत्यनेन सूत्रेण कर्तृभिन्ने कारके गम्यमाने संज्ञायाम् तत्र कर्मणि घय प्रत्ययः भवति। तस्मात् समस्यते असौ समासः इति व्युत्पत्त्या कर्म घयन्तः समास शब्दः निष्पन्नः भवति। पुनश्च तृतीया अपि व्युत्पत्तिः अस्माभिः क्वचित् दृष्टा। सिद्धान्त कौमुद्याः समास प्रकरणे इयं व्युत्पत्तिः न उपलभ्यते। तथापि भूषणसारस्य एका शाङ्करी टीका अस्ति। तस्यां टीकायाम् इयम् अपि व्युत्पत्तिः उपलभ्यते। का सा व्युत्पत्तिः इति चेत् समस्यते अस्मिन् इति अधिकरणपरा व्युत्पत्तिः अपि उपलभ्यते। समस्यते अस्मिन् यस्मिन् समुदाये पदद्वयं समस्यते सः समासः इति हलश्च इत्यनेन सूत्रेण अधिकरणे समपूर्वकात् अस्यतेः घञ् प्रत्यये कृते सति समास शब्दः साधितः। एवं च त्रिधा व्युत्पत्तिः अस्माकं पुरतः इदानीम् अस्ति। तर्हि का व्युत्पत्तिः अस्माभिः आश्रयणीया? कश्च पक्षः ज्यायान् कस्मिंश्च पक्षे औचित्यमस्ति इति चेत् कर्म घयन्त पक्षे औचित्यं नागेशेन अन्यैश्च टीकाकृद्भिः अन्यैश्च ग्रन्थकारैः कर्म घयन्त परा व्युत्पत्तिः अंगीकृता अस्ति। तत्र बीजं किमस्ति इति विचारयामश्चेत् प्राक्कडारात् समासः इत्यस्मिन् सूत्रे अत्र समास शब्दस्य व्युत्पत्ति प्रसंगः अस्माभिः अवलोक्यते। तर्हि यदि भावघयन्त रूपा व्युत्पत्तिः अस्माभिः अंगीक्रियते तदानीम् उत्तर ग्रन्थेषु भावघयन्तस्य समास पदार्थस्य अनन्वयापत्तिः इत्येव तत्र बीजं प्रतिपादितमस्ति। कथम् अनन्वयापत्तिः इति चेत् उत्तर ग्रन्थे सयसुपः इत्यादिषु सूत्रेषु यदा वयं सूत्रार्थं कुर्मः तदानीं सुबन्तं सुबन्तेन सह समस्यते। सुबन्तं सुबन्तेन सह समस्यते इत्यत्र सुबन्तं समस्यते समस्यते इत्यत्र कर्मपरा व्युत्पत्तिः दृश्यते, नाम कर्मणि लकारा दृश्यते। यदि च भावपरा सुबन्तं समस्यते इति उत्तर ग्रन्थस्य असंगत्यापत्तिः
तस्मादेव कारणात् सर्वैरपि नागेशेनपि अत्र समास प्रकरणे प्राक्कडारात् समासः इति शेखरे इयमेव व्युत्पत्ति अंगीकृता तस्मात् इयम् एव व्युत्पत्तिः सर्वेषां कृते अनुकूला किंच या अधिकरण घयन्त परा व्युत्पत्तिरस्ति सापि व्युत्पत्ति अत्र अंगीकर्तुं शक्या तस्याः व्युत्पत्तेः स्वीकारेपि न काचित् विप्रतिपत्तिः इति विद्वद्भिः अनुशीलितमस्ति। एतावता किमागतं समासस्य त्रिधा व्युत्पत्तिरस्माभिः उपलभ्यते तत्र या कर्मघयन्ति रूपा या व्युत्पत्ति अस्ति सा सर्वतो भावेन जायसी अतः सा व्युत्पत्ति अस्माभिः अत्र अंगीक्रियते। एतावता प्रसंग संगत्याः निरूपणं समास व्युत्पत्तेः निरूपणं जातं। ततः परं तृतीयः क्रमः अस्माभिः समास लक्षणं किम् इति अवश्यं स्वीकर्तव्यम्। समास लक्षण विषयेपि विदुषां मतैक्यं नास्ति। बहुभिः शास्त्रकृद्भिः समासस्य बहूनि तत्तल्लक्षणानि प्रोक्तानि तथापि अत्र अस्माकं शब्दशास्त्रे कीदृशं लक्षणं ग्राह्यम् इति अवश्यं विचारणीयम्। तर्हि समासस्य लक्षणम् अस्माभिः इदानीं विधीयते। समासस्य लक्षणं तत्र तावत् समसनं समासः इति व्युत्पत्त्या यल्लक्षणं क्रियते तत्तु व्युत्पत्त्यानुसारी लक्षणम् अस्ति। परं लक्षणं नाम किम्? किमर्थं लक्षणम् अस्माभिः विधीयते? यदि च लक्षणं न क्रियते तर्हि का वा आपत्तिः इति चेत् व्यावृत्तिर्व्यवहारो वा लक्षणस्य प्रयोजनम् इति शास्त्रकृद्भिः असकृत् व्यवह्रियते। व्यावृत्तिर्व्यवहारो वा लक्षणस्य प्रयोजनम्, लक्षणस्य प्रयोजनं व्यावृत्तिः एवं च व्यवहारः। तर्हि यथा अन्यत्र अस्माभिः कारक प्रकरणे क्रियाजनकत्वं कारकत्वम् इत्युच्यते तदानीं कर्मादीनां कारकत्व व्यवहारः भवति, सम्बन्धादीनां तत्र व्यावृत्तिर्भवति। अतः तत्र किं नाम कारकं? क्रियाजनकत्वं कारकम् इति लक्षणं तत्र कारकस्य अंगीकृतमस्ति। तेन कर्मादीनां कारकत्व व्यवहारः सम्बन्धादीनां व्यावृत्तिश्च भवति। तथैव प्रकृतेऽपि समासस्य किं लक्षणं? तादृशं लक्षणं किं? समासाधिकार पठितत्वं समासत्वम् इत्यपि लक्षणं तत्र अस्माभिः ग्रन्थेषु उपलभ्यते। किंच अन्ये ये ग्रन्थकाराः सन्ति नैयायिकाः ते तावत् विभक्तिशून्यत्वे सति पूर्वपदक नाम समुदायत्वं समासत्वम् इत्थं भूतं समासस्य लक्षणं कुर्वन्ति। किन्तु इदं लक्षणं विभक्तिशून्यत्वे सति पूर्वपदक नाम समुदायत्वं समासत्वम् इति यदि क्रियते चेत् तदानीं जहिजोडम् इत्यादिषु तिगंत घटितेषु समासस्थलेषु लक्षणस्य अव्याप्त्यापत्तिः। किंच गवीत्ययमाह इत्यादि वाक्यानामपि समासत्वापत्तिः। अतः नैयायिकोक्तम् इदं लक्षणम् अस्माभिः स्वीकर्तुं न शक्यम्। समासाधिकार पठितत्वं समासत्वम् इदमपि लक्षणं तावत् समीचीनम् एव। तथापि केनचित् अत्र कश्चन दोषः प्रतिपादितः। स च दोषः कः इति चेत् तस्य अयमभिप्रायः यदि समासाधिकार पठितत्वं समासत्वम् इति लक्षणं समासस्य विधीयते चेत् तदानीं इतर व्याकरण दर्शन व्याकरण ग्रन्थेषु समासाधिकारः न प्राप्यते इति तत्र खण्डने बीजं प्रतिपादितमस्ति। इतर व्याकरण ग्रन्थेषु नाम पाणिनी इतर व्याकरण ग्रन्थेषु इति कदाचित् तत्र अभिप्रायः। एवं च पाणिनी इतर व्याकरण ग्रन्थेषु समासाधिकारः न प्राप्यते तर्हि तत्र समास लक्षणस्य अव्याप्त्यापत्तिः। तस्मात् समासाधिकार पठितत्वम् इदं लक्षणम् अस्माभिः न स्वीक्रियते। तर्हि किं लक्षणं ग्राह्यं? तथा सति तत्र काश्यां परम्परायां गुरवः समासस्य लक्षणं
एवं प्रतिपादयन्ति स्म यत् पाणिनीय संकेत संबंधेन समास पदवत्वं समासत्वम् इति समासस्य लक्षणं सर्वतो भावेन निर्दुष्टम् इदं लक्षणं कुत्रापि अस्य लक्षणस्य व्यभिचारः येन केनापि कर्तुम् अशक्यः। तथापि विलक्षण मतयाः केचन भवेयुः, कदाचित् अत्र दोषान् प्रदर्शयेयुः, तथापि एतावत् पर्यन्तं तत्र दोषाः अस्माभिः न परिलक्षिताः। पाणिनीकृत संकेतः यत्र भवति, पाणिनीकृतः संकेतः यत्र तत्रैव समासः इति व्यवहारः अस्माभिः स्वीक्रियते। तर्हि पाणिनी विरचितानि यानि सूत्राणि तैः सूत्रैः यत्र यत्र संकेतः विहितः तत्र तत्र समासत्व व्यवहारः अस्माभिः विधीयते। एवं च व्याकरण शास्त्र प्रणीति पाणिन्यादि मुनि कृत संकेत संबंधेन समास पदवत्वं समासत्वम् इति समासस्य निष्कृष्टं लक्षणम् अस्माकं समीपे आगतम्। तर्हि व्यावृत्तिर्व्यवहारो वा लक्षणस्य प्रयोजनम् इत्युक्तमस्ति। तर्हि इदानीं समासस्य यद् लक्षणम् आगतम्, एतेन लक्षणेन उपकृष्णं शिवकेशवौ मातापितरौ पीताम्बरः इत्यादिषु स्थलेषु पाणिनीकृत संकेत संबंधेन समास पदवत्वमस्ति। तस्मात् अत्र सर्वत्रापि समासत्व व्यवहारः आञ्जस्येन जायते। व्यावृत्तिर्तर्हि कस्य भवति? व्यावृत्तिर्नाम का? व्यावृत्तिः इत्युक्ते इतरभेदानुमितिः। व्यावृत्तिर्नाम इतरभेदानुमितिः। तर्हि इतरभेदः इत्युक्ते किम्? यः यस्मात् व्यावर्त्यते। कः कस्मात् व्यावर्त्यते इत्युक्ते यथा समासपदवत्वं किं व्यावर्तयति? समासपदवत्वं वाक्यं व्यावर्तयति। अतः वाक्यात् भिन्नः समासः। एतावता किमागतं? वाक्यस्य गवीत्ययमाह रामः वनं गच्छति इत्यादि वाक्यानां समासत्व व्यवहारः न भवति। किंच ईशकृष्णौ राजपुरुषः इत्यादिषु स्थलेषु व्यवहारः भवति। अत्र एकं दृष्टान्तम् उपस्थापयामः। यथा अस्माभिः पृथिव्याः लक्षणं तर्कसङ्ग्रहे क्रियते, गन्धवत्वं पृथिव्याः लक्षणं। तर्हि गन्धवत्वं पृथिव्याः लक्षणं, तर्हि गन्धवत्वं किं व्यावर्तयति? पृथिवी स्वेतर समस्त भिन्ना गन्धवत्वात् यन्नैवं तन्नैवम् इत्यस्माभिः अधीयते खलु। एवं च गन्धवत्वं पृथिवी स्वेतर समस्त भिन्ना गन्धवत्वात् यन्नैवं तन्नैवम्। तत्र एवं भेदानुमितिः अस्माभिः, इतर भेदानुमितिः अस्माभिः विधीयते। तथैव प्रकृतेपि अस्माभिः करणीयं। समासः स्वेतर समस्त भिन्नाः पाणिनीय संकेत संबंधेन समास पदवत्वात् यन्नैवं तन्नैवम् इत्येवं रीत्या अत्र अस्माभिः व्यावृत्तिर्व्यवहारो वा समासस्य प्रयोजनम् इत्यपि एतावता प्रतिपादितं भवति। तर्हि पाणिनीय संकेत संबंधेन समास पदवत्वं समासत्वम् इति निर्दुष्टं लक्षणम् आगतम्। एतेन लक्षणेन तत्र वाक्यानां व्यावृत्तिः, राजपुरुष इत्यादीनां समासत्व व्यवहारश्च जायते। एतावता अस्माभिः किं ज्ञातं? प्रसंग संगतिः ज्ञाता, तत्र समास व्युत्पत्तिः ज्ञातः। इदानीं समासस्य लक्षणं ज्ञातम्। इतः परं वयं बहुव्रीहि समासं प्रति गच्छामः। तर्हि व्यापक धर्मावच्छिन्न समासस्य लक्षणम् अस्माभिः ज्ञातं। व्याप्य धर्मावच्छिन्नस्य बहुव्रेः लक्षणं किम्? इदमपि इदानीम् अस्माभिः ज्ञेयं भवति। तर्हि तत्र सामान्य ज्ञानम् अस्माकं जातम्। इदानीं विशेष ज्ञानं प्रति प्रविशामः। तर्हि बहुव्रीहि समासः, समासस्य भेदाः तत्र बहवः समासस्य भेदाः प्रतिपादिताः। तत्र भेदान् प्रत्यहं न गच्छामि, यतोहि इति पदं श्रुत्वा एव
तत्र बहुव्रीहि समासस्य लक्षणम् अस्माकं पुरतः आयाति। इदानीम् इदमपि अत्र विचारणीयमस्ति, समास संज्ञा अस्ति न वा? यतोहि यथा वृद्धिरादैच् अदेङ् गुणः इत्यादिभिः सूत्रैः संज्ञासंगी भावत्वेन संज्ञा प्रतिपादिताः, तथैव भण्याचार्येण समास संज्ञा कृता अस्ति न वा इति अस्माभिः वैयाकरणैः विवेचनीयम्। यतोहि संज्ञासूत्रेषु प्रायः संज्ञासंगी भावः भवति, तथापि यथा वृद्धिरादैच् इत्यादिषु दृश्यते, किन्तु वैयाकरणैः समास संज्ञापि अंगीकृता अस्ति। तर्हि समास संज्ञाविधायकं सूत्रं किम् इति प्रश्ने सति प्राक्कडारात् समासः इति सूत्रं संज्ञाविधायकं सूत्रं नाम संज्ञाविधायकं सत् संज्ञाधिकार सूत्रम् इति तत्र व्याख्यानं विधीयते। न केवलं तद् अधिकार सूत्रं भवति, अपि तु तद् संज्ञाधिकार सूत्रं भवति। यथा भवन्तः अत्र ये शेखरम् अधीतवन्तः ते कदाचित् स्मरन्ति, यथा वयं षड्लिङ्ग् प्रकरणं पठामः तदानीं प्रत्ययः इति सूत्रम् उपक्रम्य नागेशभट्टः लिखति संज्ञाधिकारः इति लिखति। तर्हि संज्ञाधिकारः इति कथने सति तत्र भैरवमिश्रः कथयति, अयि भोः अत्र संज्ञासंगी भावः न परिलक्ष्यते, कथं भवान् संज्ञाधिकारः इति ब्रूते? तदा नागेशः तत्र कथयति, संज्ञात् अवगमस्तु व्याख्यानात् इति। संज्ञात् अवगमस्तु तत्र व्याख्यानात् भवति, यतोहि व्याकरणशास्त्रे यत्र यत्र संशयः तत्र यत्र व्याख्यानात् एव व्याख्यानात् एव प्रतिपत्तिः भवति, निश्चयः भवति। अतः संज्ञात्व अवगमः व्याख्यानेन तत्र अस्माभिः क्रियते। तर्हि कीदृशं तत्र व्याख्यानं तत्र नाहं गच्छामि। तत्र कीदृशं व्याख्यानम् इति चेत् विषयं त्यक्त्वा अग्रे गन्तुं मनः न भवति। तर्हि तत्र व्याख्यानं कीदृशम् इति चेत् प्रत्ययः उत्तरेषु सूत्रेषु उत्तरसूत्रेषु उपतिष्ठते। यथा गुप्तिच्किद्भ्यः सन् इति चिन्त्यताम्, तस्मिन् सूत्रे गुप्तिच्किद्भ्यः सन् प्रत्ययः भवति। इदानीं तत्र भैरवमिश्रः कथयति, प्रकृते उत्तरसूत्रेषु प्रत्ययस्य समानाधिकरण्यत्वात् पूर्वोच्चरितानां संज्ञिनः परोच्चरितानां संज्ञात्वम् इति तत्र प्रतिपादितं भवति। यथा अदेङ् गुणः इत्यादिषु स्थलेषु पूर्वोच्चरितानां संज्ञित्व व्यवहारः, उत्तरोच्चरितानां संज्ञात्व व्यवहारः, तथैव उत्तर सूत्रेषु प्रत्ययः यत्र यत्र उपतिष्ठते ततः प्राक् कश्चन प्रत्ययः भवति। अतः तस्य सः एव प्रत्ययः तत्र संज्ञित्वेन उपतिष्ठते, प्रत्ययः तत्र संज्ञा भवति। एवं च तत्र व्याख्यानात् संज्ञाधिकारः तत्र प्रतिपादितः। एवं च प्रकृतेऽपि प्राक्कडारात् समासः इत्यत्र समासः इति संज्ञा, अत्रापि एतादृशमेव व्याख्यानं। नाम अत्र कीदृशं व्याख्यानं कर्तव्यं, येन व्याख्यानेन तत्र संज्ञिनः लाभः स्यात् तदानीम् उच्यते। अत्र या संज्ञा अस्ति सा संज्ञा अन्वर्था संज्ञा। नाम समस्यते असौ समासः इति व्युत्पत्त्या यः विग्रह पदार्थे प्रविष्टः सः एव अत्र संज्ञित्वेन अस्माभिः स्वीक्रियते। एवं च विग्रहत्वेन उपस्थितस्य संज्ञित्वं तत्र समासस्य संज्ञा। एवं च यत्र यत्र समस्यते पदद्वयं तस्यैव समासत्वम् इति व्यवहारः। एतावता अस्माभिः समास संज्ञापि ज्ञाता। इदानीम् अग्रे बहुव्रीहि संज्ञा। बहवः व्रीहयः यस्य यस्मिन् वा असौ बहुव्रीहि इत्थं भूतेन व्याख्यानेन अन्य पदार्थस्य लाभो भवति। तर्हि अन्य पदार्थः एव तत्र संज्ञी भवति, बहुव्रीहि संज्ञा भवति। शेषो बहुव्रीहि इत्यनेन सूत्रेण तत्र बहुव्रीहि संज्ञा दीयते। इदमपि सूत्रं संज्ञाधिकार सूत्रम्। उत्तरसूत्रेषु अस्य अधिकारः अपि अस्ति, किञ्च
उत्तरसूत्रेषु संज्ञात्वेन संज्ञाधिकारः अपि तत्र उपतिष्ठते। इदानीं बहुव्रीहि समासस्य अस्माभिः 15 भेदाः क्रियन्ते। बहुव्रीहि समासे केवलं 5 सूत्राणि समागतानि। 5 सूत्रैः एव सर्वत्र संस्कृत वाङ्मये बहुव्रीहि समासः अस्माभिः कर्तुं शक्यते। अनेकमन्य पदार्थे इति प्रथमं सूत्रमस्ति। संख्यया व्यया सन्नादूराधिक संख्या संख्यये इति द्वितीयं सूत्रं। लिङ्गनामान्तराले इति तृतीयं सूत्रं। तत्र तेनेदमिति स्वरूपे इति चतुर्थं सूत्रं। तेन सहित तुल्ययोगे इति पंचमं सूत्रम्। एभिः 5 सूत्रैः एव तत्र अस्माभिः बहुव्रीहि समासः विधीयते। अत्र अनेकमन्य पदार्थे इत्यस्मिन् सूत्रे 3 वार्तिकानि अपि समागतानि। प्रादिभ्यः धातुजस्य वाच्यो वाचोत्तरपदलोपः इत्येकं वार्तिकम्। अनेन वार्तिकेन पूर्वपदस्थस्य उत्तरपदलोपः भवति। अतः एतस्य समासस्य तत्र व्यवहारः पूर्वपद लोप बहुव्रीहि इति तत्र व्यवहारः अस्माभिः कर्तुं शक्यते। किञ्च तस्मिन्नेव अनेकमन्य पदार्थे इत्यस्मिन् सूत्रे अपरमपि वार्तिकं समागतमस्ति। नयोस्त्यर्थानां वाच्यो वाचोत्तरपदलोपः। अनेन वार्तिकेन यत्र समासः तस्य समासस्य कृते नयर्थ बहुव्रीहि इति व्यवहारः अस्माभिः क्रियते। एवमेव सप्तम्युपमान पूर्व पदस्य वाच्यो वाचोत्तरपदलोपः इति तृतीयं वार्तिकम् आगतम्। अनेन वार्तिकेन तावत् उपमान पूर्वपद बहुव्रीहि इति समासः क्रियते। तर्हि आहत्य अस्माभिः किं दृष्टं? बहुव्रीहि समास विधायकानि 5 सूत्राण्येव सन्ति। किञ्च 3 यानि वार्तिकानि समागतानि वस्तुतस्तु तैः वार्तिकैः समासः न क्रियते, अपि तु तैः वार्तिकैः पूर्वपदस्थस्य उत्तरपदस्य लोपः एव विधीयते। तस्मात् सर्वत्र सूत्रैः एव तत्र समासः भवति। इदानीं बहुव्रीहि समासस्य द्विधा विभागः अस्माभिः कर्तुं शक्यते। सामान्य बहुव्रीहिः, विशेष बहुव्रीहिश्च। सामान्य बहुव्रीहि तावत् 6 विधा भवति। यथा द्वितीयार्थ बहुव्रीहि, तृतीयार्थ बहुव्रीहि, चतुर्थ्यर्थ बहुव्रीहि, पंचम्यर्थ बहुव्रीहि, षष्ठ्यर्थ बहुव्रीहि, सप्तम्यर्थ बहुव्रीहि। एवं रीत्या 6 भेदाः सामान्य बहुव्रीहेः भवन्ति। व्यधिकरण बहुव्रीहि इत्यपि एका भेदः। यद्यपि व्यधिकरण बहुव्रीहि अनेकमन्य पदार्थे अथवा संख्यया व्यया सन्नादूराधिक संख्या संख्यये इत्यादिभिः सूत्रैः न विधीयते। तथापि व्यधिकरण पदः बहुव्रीहि अस्माभिः दृश्यते। तर्हि स च कथं भवति इति इदानीं निरूप्यते। सप्तमी विशेषणे तत्र बहुव्रीहौ इति एकं सूत्रं तत्र आगतमस्ति। यत्र सप्तम्यन्तं पदं बहुव्रीहि समासे भवति तस्य अलुक् भवति। वस्तुतस्तु अनेकमन्य पदार्थे इत्यस्मिन् सूत्रे शेषो बहुव्रीहि इत्यस्मात् सूत्रात् शेष पदार्थस्य उपस्थितिर्विद्यते। शेष पदार्थानाम् उक्ताद् अन्यः शेषः। तर्हि किम् उक्तमस्ति? द्वितीयाश्रितातीत इत्यादिभिः सूत्रैः द्वितीया, तृतीया, चतुर्थी, पंचमी, षष्ठी, सप्तमी इत्यादयाः विभक्तयाः एव उक्ताः। प्रथमा विभक्ति न केनापि उक्ता। तस्मात् प्रथमार्थे प्रथमान्तानां सुबन्तानाम् एव अन्य पदार्थे बहुव्रीहि समासः भवति इति सिद्धम्। एतावता किमागतम्? प्रथमान्तपदानाम् एव तत्र बहुव्रीहि समासः। प्रकृते सप्तमी विशेषणे बहुव्रीहौ इत्यनेन सूत्रेण बहुव्रीहि समासे सप्तम्यन्तस्य पदस्य पूर्वप्रयोगः सप्तम्यन्तस्य पदस्य पूर्वप्रयोगः इति प्रतिपाद्यते। इदानीं सूत्रेण सर्वत्रापि प्रथमान्तानां पदानाम् एव अन्य पदार्थे समासः विधीयते। तर्हि प्रकृते सप्तम्यन्तं पदमेव न उपतिष्ठते। तर्हि कथम् अस्मिन् सूत्रे सप्तम्यन्तस्य पदस्य उपादानं? तथा सति तद्व्यर्थं, तद्व्यर्थि बहुव्रीहि अपि अस्ति।
एतावता एव व्यधिकरण पद बहुव्रीहि ज्ञाप्यः अस्ति, न तु केनचित् सूत्रेण विहितः। एवं च ज्ञाप्यः यः व्यधिकरण पद बहुव्रीहि इति द्वितीयः। पुनश्च संख्यया व्यया सन्ना दूराधिक संख्या संख्यये इत्यनेन सूत्रेण यः बहुव्रीहि समासः विधीयते तस्य कृते संख्योत्तर पदः बहुव्रीहि इति व्यवहारः। तस्मिन्नेव सूत्रे द्वित्राः इत्यादयः प्रयोगः अपि भवन्ति, तस्य कृते संख्यो उभय पदः बहुव्रीहि इति व्यवहारः। अथवा संशय बोधक बहुव्रीहि इत्यपि व्यवहारः तत्र कर्तुं शक्यः। इदानीं किञ्चित् उच्यते अत्र विशेषे स्थले द्वौ वा त्रया वा इत्यर्थे द्वित्राः संख्यया व्यया सन्ना दूराधिक संख्या संख्यये इत्यनेन सूत्रेण समासः विहितः। तत्र बहुभिः उच्यते अत्र द्वित्राः इत्यत्र द्वयोः त्रयाणां वा नाम उभयोः पदार्थयोः प्राधान्यम् अवलोक्यते अस्माभिः। तस्मात् अत्र उभय पदार्थस्य प्राधान्यत्वात् बहुव्रीहि समासस्य यद् अन्य पदार्थ प्रधाना बहुव्रीहि इत्थं भूतं यल्लक्षणं कृतमस्ति तल्लक्षणम् अत्र न गच्छति। तस्माद् तत्र लक्षणे प्रायः इति पदं निवेशनीयं। तस्मादेव कारणात् प्रायेण अन्य पदार्थ प्रधाना बहुव्रीहि इति बहुव्रीहे लक्षणं स्वीक्रियते। किन्तु इदानीम् अत्र विचार्यताम्, द्वौ वा त्रया वा इति विग्रहे तत्र या वा शब्दा विग्रहे वाक्ये श्रूयते तस्य अर्थः संशयः। अनिश्चयो वा तर्हि अनिश्चयार्थे अयं बहुव्रीहि। अनिश्चयार्थे बहुव्रीहि यदा भवति तदानीं द्वन्द्व समासात् अत्र अस्ति वैलक्षण्यम्। वस्तुतस्तु टीकाकृद्भिः एवं रीत्या प्रतिपादितमस्ति, किन्तु अत्र सुधया विभावयन्तु। द्वित्राः इत्यत्र या समासः कृतः, द्वित्राः आनीयन्ताम् इति यदा अस्माभिः वाक्यं प्रयुज्यते तदानीं कस्य आनयनं भवति? कदाचित् द्वयोः आनयनं भवति, कदाचित् त्रयाणां वा आनयनं भवति। द्वयोः पृथक् आनयनं, त्रयाणां वा पृथक् आनयनम् इति तावत् अस्माभिः न दृश्यते, न च अनुभूयते। तर्हि द्वित्राः आनीयन्ताम् इति कथनेन कदाचित् त्रयाणाम् आनयनं, कदाचित् द्वयोः आनयनम्। एतावता व्याख्यानेन किं प्रतिपादितं भवति? उभयोः पदार्थयोः आनयनं तावन्नास्ति। कदाचित् द्वयोर् आनयनं, कदाचित् त्रयाणां वा आनयनं। किन्तु अन्यत्र पश्यन्तु, यत्र यत्र द्वन्द्व समासः ईश कृष्णौ पूजयति तत्र पूजायाम् उभयो अन्वयः, सर्वत्रापि क्रियायाम् उभयो अन्वयः भवति। रामकृष्णौ जानामि, रामकृष्णौ पश्य, धवखदिरौ छिन्धि इत्यादिषु सर्वत्र स्थलेषु उभयो पदार्थयो यथा प्राधान्यम् अस्माभिः परिलक्ष्यते तथा अत्र द्वौ वा त्रय वा इत्यत्र उभयो पदार्थयोः प्राधान्यम् अस्माभिः न परिलक्ष्यते, नाम युगपन्न परिलक्ष्यते। कदाचित् द्वयोर् आनयनं, कदाचित् वा त्रयाणाम् आनयनम् इति तत्र प्राधान्यस्य व्यवहारः अस्ति। तथापि तत्र टीकाकृद्भिः उच्यते अत्र उभयो प्राधान्यमस्ति। उभयो प्राधान्यं कथम् इति चेत् तत्र क्रमेण प्राधान्यमस्ति, एककालावच्छेदेन उभयो प्राधान्यं नास्ति। तस्मात् तत्र अन्य पदार्थे एव प्राधान्यम् अस्माभिः इदमेव लक्षणम् अन्य पदार्थ प्रधाना बहुव्रीहि इति वक्तुं शक्यते। अन्यत्र तत्र अन्यत्रापि समास स्थलेषु क्वचित् व्यभिचारः अस्ति, तस्मात् कारणादेव प्रायेण इति दलं तत्र निविष्टमस्ति। आस्तां तावत् इदानीम् अनेकमन्य पदार्थे इति सूत्रेण यः समासः अस्माभिः विधीयते स च समासः सामान्य बहुव्रीहि इति व्यवह्रियते। इदानीं प्राप्तम् उदकं यं सः प्राप्तोदकः
ग्रामः इत्यत्र द्वितीयार्थे बहुव्रीहिः। इदानीं द्वितीयार्थे बहुव्रीहिः कथम अत्र अन्य पदार्थस्य प्राधान्यं समस्यमान पदार्थ अतिरिक्त पदार्थस्य प्राधान्यम् अत्र अस्माभिः परिलक्ष्यते। इदानीं समस्यमान पदार्थ अतिरिक्त पदार्थस्य प्राधान्ये वर्तमाने सत्येव अनेकमन्य पदार्थे इत्यनेन सूत्रेण समासः अस्माभिः विधीयते। स च समासः बहुव्रीहि समासः। यथा प्राप्तम् उदकं यं सः, अथवा पुल्लिंगे उदाहरणं पश्यामः प्राप्तः आनन्दः यं सः प्राप्तानन्दः पुरुषः। इदानीं प्राप्तानन्दः पुरुषः इत्यत्र प्राप्तः इति प्रथमान्तम् आनन्दः इत्यपि प्रथमान्तं यम् इति कर्मबोधकं द्वितीयान्तं पदम्। तर्हि द्वितीयान्तं यद् अन्य पदार्थः नाम समस्यमान पदार्थ अतिरिक्त पदार्थः यत् पदार्थः तत्पदार्थः कः कर्मत्व बोधक पदार्थः। तस्मिन् कर्म अन्य रूप कर्मणि अर्थे अत्र बहुव्रीहि समासः अस्माभिः विधीयते। एवं च बहुव्रीहि समासे किं भवति पूर्वं भवद्भिः अधीतं स्यात् आदौ समासः भवति, समासात् परं कृत्तद्धित समासाश्च इत्यनेन समास प्रातिपदिक संज्ञा भवति। प्रातिपदिक संज्ञायां सुपो धातु प्रातिपदिकयोः इत्यनेन सुपां लुक् भवति। तदा अनन्तरं पुनः सुविभक्ति आयाति, ततश्च प्राप्तानन्दः इति रूपं भवति। इदानीम् अत्र कश्चन विचारः अस्ति, यदि समयः अस्ति चेत् इतोपि अत्र विचारः उपस्थाप्यते। इदानीं दशनिमेषेषु उपसंहरन्तु कृपया। एवं बहु अस्ति तत्र, तथापि अत्र रमणीयः विषयः अस्ति, अतः किञ्चित् उपस्थाप्यते। प्राप्तः आनन्दः यं सः प्राप्तानन्दः पुरुषः इति तत्र अस्माभिः समासः विधीयते। इदानीं शाब्दबोध विषये अत्र कश्चन विचारः अस्माभिः उपस्थाप्यते। भट्टोजि दीक्षितस्य अत्र भिन्नं मतमस्ति, नागेश भट्टस्य तत्र भिन्नं मतमस्ति। अतः अत्र उभयोः मतं किञ्चित् वयं परिशीलयामः। प्राप्त आनन्दः यम् असौ प्राप्तानन्दः कश्चन पुरुषः, तर्हि इदानीं प्राप्तः आनन्दः यम् इति प्राप्तानन्दः इत्यस्य विग्रहवाक्यम्। विग्रहवाक्यात् श्रीमतः भट्टोजि दीक्षितस्य मते शाब्दबोधः कीदृशः। तदा भट्टोजि दीक्षितः कथयति यत् कर्मक प्राप्त कर्तृक आनन्दः इति विग्रहवाक्यात् शाब्दबोधः तत्र भट्टोजि दीक्षितेन अंगीक्रियते। पुनरेकवारम् उच्यते यत् कर्मकः प्राप्त कर्तृकः आनन्दः इति शाब्दबोधः विग्रहवाक्यात् श्रीमता भट्टोजि दीक्षितेन अंगीक्रियते। समस्ते तु तादृशः वाक्यार्थबोधः शाब्दबोधः वा भट्टोजि दीक्षितेन नाङ्गीक्रियते। तर्हि समस्ते कीदृशः शाब्दबोधः तदा उच्यते प्राप्त कर्तृक आनंद कर्तृक प्राप्त कर्मक पुरुषः इति तत्र बोधः भवति। एवं च किम् आदमे तावता प्राप्ति यत् कर्मक प्राप्ति कर्तृक आनन्दः इति विग्रहवाक्याद् बोधः। समस्ते यः बोधः अस्ति स च बोधः आनंद कर्तृक प्राप्त कर्मक पुरुषः इति बोधः। एवं च किमस्ति विग्रहवाक्यात् भिन्ना शाब्दबोधः, समासात् भिन्नः वाक्यबोधः, वाक्यार्थबोधः इति श्रीमता भट्टः
तावत् नागेशाय न समीचीनः इति। यतो हि श्रीमता नागेश भट्टेन तु तत्र खण्ड्यते। विग्रह वृत्ति विग्रहोः समानार्थकत्वम् इति भगवता भाष्यकारेण महाभाष्ये कालः परिमाणिना इत्यस्मिन् सूत्रे प्रतिपादितमस्ति। एवं च तस्मिन् सूत्रे भगवता भाष्यकारेण प्रोक्तं यत् वृत्तिविग्रहोः विग्रहः समानार्थकत्वम्। इदानीं वृत्तिविग्रहो समानार्थकत्वं दीक्षितमते न संगच्छते। यतो हि वृत्तौ पृथक् बोधः, विग्रहतः पृथक् वाक्यार्थबोधः दीक्षितस्य मते आगच्छति। एवं च एकार्थी भावः अपि व्यत्यासेन कल्प्यः इति तत्र नागेशेन प्रतिपादितमस्ति। तर्हि इदानीं के दोषाः दीक्षितस्य मते समागताः सन्ति? वृत्तिविग्रहो समानार्थकत्वभङ्गः इत्येका दोषः, किञ्च व्यत्यासेन विशेषणभावस्य व्यत्यासः भवति। एकत्र पुरुषस्य प्राधान्यं, एकत्र कर्मणः प्राधान्यं, नाम प्राप्तिरूप कर्मणः प्राधान्यं भवति, एकत्र तावत् पुरुषस्य प्राधान्यं भवति इति रीत्या विशेषणभावस्य तत्र व्यत्यासः अस्माभिः परिलक्ष्यते। एवं च वृत्तिविग्रहो समानार्थकत्व नियमभङ्गः अस्ति, किञ्च व्यत्यासे एकार्थी भाव कल्पना करणीया भवति। तस्मात् कारणात् अयं यः दीक्षितस्य शाब्दबोधः सः अकिञ्चित्करः। तस्मात् कीदृशः तत्र शाब्दबोधः ग्राह्यः? अन्यापि दोषः दीक्षितस्य मते कश्चन अस्ति। प्रियव्रत महोदयः किञ्चित् शृण्वन्तु। अन्यापि दोषः तत्र अस्ति इति चेत् बहुव्रीहि समासः प्राप्त भार्या यं सः प्राप्त भार्यः इत्यत्र पुंवद भाव अनापत्ति रूप दोषः तत्र दत्तः अस्ति। पुंवद भाव अनापत्ति रूप दोषः कथं भविष्यति? तदा तत्र नागेशेन प्रोक्तं स्त्रियाः पुंवद भाषित पुंसकादनु समानाधिकरणे अपूर्णे प्रियादिषु इत्यनेन सूत्रेण समानाधिकरण्ये नाम तुल्ये प्रवृत्ति निमित्ते स्त्रीवाचकं यत् पूर्वपदं भवति तस्य पुंवद्भावः भवति कदा? समानाधिकरण्ये। तर्हि तत्र समानाधिकरण्यं कीदृशं? तदा नागेशः कथयति तत्र समानाधिकरण्यम् एक धर्मी बोधकत्व रूपम्। एक धर्म डिस्कनेक्ट संजाता मन्ये नेटवर्क समस्या समयः अतीतः इति कृत्वा प्रायशः नेट समस्या संजाता इति मन्ये। इदानीं गणे न सन्ति ते। कौन हला किम जाता नेट नेट सरीगला बोलते तांकर ना कोन लागुचे हठात डिस्कनेक्ट हेगला। जादूगरंकर कोन सरीगला नहीं नहीं सर सर नेट डिस्कनेक्ट हेगला सर बोधे से नेट सरी तो पैकेज सरी तो अच्छा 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 हां समय टिके तुम्हें ऐ सुना सर सर ये बुद्धेश्वर प्रियव्रत सर सर अच्छा तुम्हें सारी दियो मु टिके लीव कर जाउची मु आ गोटे मीटिंग अछि एखिनी सर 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 ठीक ठीक अछि गाड़ी आसलानी मु पळौची आ एटा लीव कर जाउची है सर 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 हां आगामी रे देखा हबो। बहुत बहुत शुभेच्छा। बहुत ये सर सर प्रणाम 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 और आइए नमस्कार नमस्कार।
आईडी सार भी लीव कर जाइछन्ते बोले हां आईडी सार भी लेफ्ट कर जाइछन्ते नेट प्रॉब्लम है थिले से एबे किछ 10 मिनिट पूर्व लेफ्ट करता यदुवीर पूर्वरु से लेफ्ट ही थिले मु देखिथिले से लेफ्ट ही थिले बोले कोन काम थियो ना कोन ना नेट समस्या ही तो ना ये प्रेम तो वर्षा होती पूरी ओहो बड़ी वर्षा होती पट जोशी साथ के समन्वय कर दियंतु तापर सर देबा हां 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 से बोले तांग नेट से नेट ठीक ठीक हो नहीं पड़ुची हां वर्षा में घड़ जड़ी मरची वर्षा हो जैसे में इन आरंभ होला इन तो 10 मिनिट आरंभ होला हां जोर होची बर्तन ने पूरा जोर दोची बिजली कहि होबनी ने नल तो कहि ठीक है चले सारी दे हां हां सारी लास्ट कर हां प्रायशः अत्र नेटवर्क समस्या अत्र तु अस्माभिः किमपि कर्तुं न शक्यते अत्र दैवाधीनं सर्वं अतः नितान्तं वयमत्र कृतकृत्याः यदुवीर स्वरूपशास्त्रिणां दिग्दर्शन व्याख्यानेन नूनम् अयं विषयः महान् वर्तते बहुव्रीहि समासो नाम समासेषु अयं विषयः महान् विषयः किञ्च तत्र समन्वय प्रकारोपि काचित् प्रकारोपि भिन्न एव तस्मात् अत्र समयः व्यतीयापितः इतोपि बहु वक्तव्यम् आसीत् तेषां वक्तॄणां तथापि अत्र कालेन बद्धाः वयं किञ्चित् कराः वयम् अत्र अतः पौनः पुण्येन अत्र मुख्यवक्तॄणां शब्दशास्त्रे कृतश्रमाणाम् अस्मन् मित्रमणिनां यदुवीरस्वरूपशास्त्रिणां कार्तज्ञं व्याहरामः इदानीं अत्र नेट् समस्या कारणतः आसंदा तरफ मधुकेश्वर भट्ट द्वंद्व समास हां ठीक है चल दियो मु साथ दे इदानीं समन्वयकाः आचार्याः बुद्धेश्वर षडङ्गिवर्याः अनुरुध्यन्ते यद् तत्र कार्तज्ञाविष्करणपुरस्सरम् आगामिनि भानुवासरे कः खलु विषयः कश्च वक्ता स्यात् इति उद्घोष्य शान्तिमन्त्रेण च सभामिमाम् अवसादयन्तु इति आचार्याः षडङ्गिवर्याः। धन्यवादाः प्रियव्रतमिश्र महोदयाः वयं तु अद्य धन्यधन्याः अस्माकं यः प्रयासः स प्रयासस्तु सफलीभूतः आचार्य यदुवीर स्वरूप शास्त्री महोदयानां या उपस्थापन शैली पुनश्च बहुव्रीहि समासस्य ये भेदाः प्रभेदाश्च सन्ति तेषां सम्यक्तया एव उपस्थापनम् आचार्यैः कृतं वस्तुतः तथैव विद्वांसः अत्र अस्माभिः अनुरुध्यन्ते एतावत् आगत्य विषयस्य परिष्कारं करिष्यन्ति एतदर्थम् अस्माकं तु अयं प्रयासः सफली जातः यदि कथञ्चिदपि अन्तिमपर्याये नेटवर्क समस्या समागता तथापि श्रेयांसि बहुविघ्नानि इति न्यायेन पुनश्च सर्वं मानवः प्राप्तुं समर्थः न भवति इति शतपथब्राह्मणे उक्तमस्ति वयं किल मनुष्याः एतदर्थम् अस्माकं कृते यत् अद्य तु प्रारब्धं वेद्यते अस्माकं यत् लभ्यं तदेव अस्माभिः भगवत्कृपया लब्धमेव प्रियव्रतस्य सुन्दरं संयोजनं पुर्याम् इदानीं तु प्रचण्डा वृष्टिर्भवति एतदर्थं किशोरपाढिवर्या अपि न दृश्यन्ते अस्तु सर्वेषां भवताम् उपस्थित्या अस्माकं कार्यक्रमः सफली जातः एतदर्थम् आदौ अस्माकं ये सभापतयः सन्ति तेषां कृते कार्तज्ञं व्याहरामि पुनश्च ये अद्य आधारपुरुषाः आसन् तेषां कृते अपि कार्तज्ञं व्याह्रियते व्यासस्य परिवारपक्षतः अद्य ये श्रोतारः सन्ति माननीयाः श्रोतारः मातृपादाः अपि च विद्वांसः विदुष्यः सर्वेषां कृते कार्तज्ञवाक्यं व्याह्रियते विशेषतः अद्य यः संयोजकः अस्माकं प्रियशिष्यकल्पः शब्दशास्त्रनिष्णातः आचार्यः प्रियव्रतः तस्य कृते अपि कार्तज्ञवाक्यं व्याह्रियते व्यासश्री परिवारपक्षतः आगामिनि भानुवासरे वयं पुनश्च अत्रैव एकत्रिताः सन्तः श्रोष्यावः प्रसिद्धाः वैयाकरणाः इदानीं तु नवदेहली
मुख्य कार्यालय केंद्रीय संस्कृत विश्वविद्यालय से मुख्य कार्यालय कार्यं कुर्वन्ति मधुकेश्वर भट्ट महोदयः तेषां मुखारविन्दात् द्वन्द्व समासं उदरीकृत वयं तावत् श्रोष्यामः। वनस्पतयः शान्ति शान्तिरेव शान्ति सामा शान्तिरेधि ओम शांति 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 ओम। यद्वीर स्वरूपाः समागताः सन्ति अस्तु मन्याः किमहं निर्गतो वा एतस्मात्